ओम अहम लक्ष्मीकांत मजुमदार ज विधानसभाया निर्वाचित सदस्य अस्मि। ईश्वरस्य शपथं स्वीकरोमि यत् अहं विधि द्वारा स्थापितं भारतस्य संविधानं प्रति सत्तां श्रद्धां निष्ठां च रक्षिष्यामि। अहं भारतस्य प्रभुताम् अखण्डतां च अक्षुण्णां रक्षिष्यामि। यत् पदम् अहं गृह्णामि तस्य कर्तव्यानां श्रद्धापूर्वकं निर्वहं करिष्यामि। वंदे मातरम। भारत माता की जय। जय श्री राम।